श्री गणेशाय नमः। अथ श्री सन्तोषी मातुरष्टोत्तरशतनाम स्तोत्रम्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणाकार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशापरिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखंकरी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा माया मान्या महादेवी महादेवी सुतोद्भवा मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः मधुरा मधुरा प्रेता मथुरानाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता शल्यादिदोषहन्त्री च सामादिगुणसेविता विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतो सदा सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धि हितप्रदा क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं गतितं लोककल्याण दायकं सौख्यवर्धनं शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्वाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणाकार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशापरिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखंकरी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था। भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवी सुतोद्भवा। मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरा प्रेता मथुरानाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता। शल्यादिदोषहन्त्री च सामादिगुणसेविता। विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतोषदा। सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धिहितप्रदा। क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी। सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं। गदितं लोककल्याण दायकं सौख्यवर्धनं। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ। आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्मवाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी। सामादिवेदि संस्तुत्या समानाधिकवर्जिता। अकारादिशकारान्ता आद्यन्तरहिताङ्गना। अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा। करुणा कारणा कार्या काशीक्षेत्रविराजिता। कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी। कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा। गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता। गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया। गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी। जया जयप्रदा जप्या जननी जन्मवर्जिता। जीविता जीविना जीव्या जीवलोकसुखङ्करी। नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी। पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता। भवा भवानी भव्यस्था भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवी सुतोद्भवा। मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरा प्रेता मथुरानाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता। शल्यादिदोषहन्त्री च सामादिगुणसेविता। विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतोषदा। सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धिहितप्रदा। क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी। सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं। गदितं लोककल्याण दायकं सौख्यवर्धनं। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्वाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणा कार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशापरिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखङ्करी नमस्कारप्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा माया मान्या महादेवी महादेवी सुतोद्भवा मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः मधुरा मधुरा प्रेता मथुरानाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता शल्यादिदोषहन्त्री च सामादिगुणसेविता विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतो सदा सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धि हितप्रदा क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं गदितं लोककल्याण दायकं सौख्यवर्धनं शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्वाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणा कार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशापरिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखङ्करी नमस्कारप्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था। भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा माया मान्या महादेवी महादेवी सुतोद्भवा मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः मधुरा मधुरा प्रेता मथुरानाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता शल्यादिदोषहन्त्री च सामादिगुणसेविता विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतोषदा सिद्धिबुद्धिसुधा सेव्या सिद्धिबुद्धिहितप्रदा क्षमारूपा क्षमाधारा शान्तिः शान्तिः शिवङ्करी सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं गदितं लोककल्याणदायकं सौख्यवर्धनं शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्मवाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणा कारणा कार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखङ्करी नमस्कारप्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा माया मान्या महादेवी महादेवी सुतोद्भवा मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः मधुरा मधुरा प्रेता मथुरानाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता शल्यादिदोषहन्त्री च सामादिगुणसेविता विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतोषदा सिद्धिबुद्धिसुधा सेव्या सिद्धिबुद्धिहितप्रदा क्षमारूपा क्षमाधारा शान्तिः शान्तिः शिवङ्करी सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं गदितं लोककल्याणदायकं सौख्यवर्धनं। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्वाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणा कार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशापरिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखंकरी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा माया मान्या महादेवी महादेवी सुतोद्भवा मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः मधुरा मधुरा प्रेता मथुरानाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता शल्यादिदोषहन्त्री च सामादिगुणसेविता विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतो सदा सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धि हितप्रदा क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं गदितं लोककल्याण दायकं सौख्यवर्धनं शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्वाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणा कार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशापरिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखंकरी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था। भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवी सुतोद्भवा। मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरा प्रेता मथुरानाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता। शल्यादिदोषहन्त्री च सामादिगुणसेविता। विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतोषदा। सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धिहितप्रदा। क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी। सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं। गदितं लोककल्याण दायकं सौख्यवर्धनं। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ। आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्मवाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी। सामादिवेदि संस्तुत्या समानाधिकवर्जिता। अकारादिशकारान्ता आद्यन्तरहिताङ्गना। अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा। करुणा कारणा कार्या काशीक्षेत्रविराजिता। कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी। कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा। गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता। गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया। गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी। जया जयप्रदा जप्या जननी जन्मवर्जिता। जीविता जीविना जीव्या जीवलोकसुखङ्करी। नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी। पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता। भवा भवानी भव्यस्था भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवी सुतोद्भवा। मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरा प्रेता मथुरानाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता। शल्यादिदोषहन्त्री च सामादिगुणसेविता। विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतोषदा। सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धिहितप्रदा। क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी। सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं। गदितं लोककल्याण दायकं सौख्यवर्धनं। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्वाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणाकार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशापरिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखंकरी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा माया मान्या महादेवी महादेवी सुतोद्भवा मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः मधुरा मधुरा प्रेता मथुरानाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता शल्यादिदोषहन्त्री च सामादिगुणसेविता विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतो सदा सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धि हितप्रदा क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं गदितं लोककल्याण दायकं सौख्यवर्धनं शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्वाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणाकारणाकार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशापरिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखंकरी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था। भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवी सुतोद्भवा। मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरा प्रेता मथुरानाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता। शल्यादिदोषहन्त्री च सामादिगुणसेविता। विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतोषदा। सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धि हितप्रदा। क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी। सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं। गदितं लोककल्याण दायकं सौख्यवर्धनं। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान्मवाप्नुयात्। सन्तोषजननी माता सर्वसम्पत्प्रदायिनी। सामादिवेदि संस्तुत्या समानाधिकवर्जिता। अकारादिशकारान्ता आद्यन्तरहिताङ्गना। अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा। करुणा कारणा कार्या काशीक्षेत्रविराजिता। कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी। कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा। गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता। गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया। गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी। जया जयप्रदा जप्या जननी जन्मवर्जिता। जीविता जीविना जीव्या जीवलोकसुखङ्करी। नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी। पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता। भवा भवानी भव्यस्था भामिनी भाविराजिता। भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा। माया मान्या महादेवी महादेवी सुतोद्भवा। मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः। मधुरा मधुरा प्रेता मथुरानाथ संस्तुता। विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी। शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता। शल्यादिदोषहन्त्री च सामादिगुणसेविता। विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा। शरण्या शारदा सीता शूलखड्गधराम्बिका। शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता। शोभना शोभनाकारा शोभमानमुखाम्बुजा। श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतोषदा। सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धि हितप्रदा। क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी। सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं। गदितं लोककल्याण दायकं सौख्यवर्धनं। शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान् सन्तोषजननी माता सर्वसम्पत्प्रदायिनी सामादिवेदि संस्तुत्या समानाधिकवर्जिता अकारादिशकारान्ता आद्यन्तरहिताङ्गना अम्लानवदनाम्लेन म्लायमानमुखाम्बुजा करुणा कार्या काशीक्षेत्रविराजिता कथाश्रवणसन्तुष्टा कामितार्थप्रदायिनी कालदेशा परिच्छिन्ना कालकाला कुटुम्बजा गुणत्रयस्वरूपार्या कुण्डभक्तगणार्चिता गुणग्रामा गुणाराध्या गुणारामा गुणाश्रया गृहार्चिता गृहाराध्या गृहस्थजनपोषिणी जया जयप्रदा जप्या जननी जन्मवर्जिता जीविता जीविना जीव्या जीवलोकसुखङ्करी नमस्कार प्रिया नम्या नादिनी विश्वमोहिनी पुण्या पुण्यप्रदा पुण्या लब्धा पुरजनाश्रिता भवा भवानी भव्यस्था भामिनी भाविराजिता भाग्यदा भारती भाव्या भार्या पुत्रसुखप्रदा माया मान्या महादेवी महादेवी सुतोद्भवा मतिर्दान्तिः कृतिः कृतिर्धृतिः कान्तिर्गतिः स्मृतिः मधुरा मधुरा प्रेता मथुरानाथ संस्तुता विजया विश्वसंसेव्या विज्ञा विज्ञानदायिनी शक्ता शक्तिस्वरूपा च शाम्भवी शम्भुलालिता शल्यादिदोषहन्त्री च सामादिगुणसेविता विघ्नहन्त्री विघ्ननाथा विघ्नराजकुलोद्भवा शरण्या शारदा सीता शूलखड्गधराम्बिका शुभा शुभप्रदा शुद्धा शुक्रवारव्रतार्चिता शोभना शोभनाकारा शोभमानमुखाम्बुजा श्रीप्रदा श्रीनिधिः श्रीसा श्रितमानसतो सदा सिद्धि बुद्धि सुधा सेव्या सिद्धि बुद्धि हितप्रदा क्षमारूपा क्षमाधारा शान्तिः शान्ति शिवङ्करी सन्तोषी मातुरित्येवं पुण्य अष्टोत्तरं शतं गतितं लोककल्याण दायकं सौख्यवर्धनं शुक्रवारे विशेषेण पठित्वा मातृसन्निधौ आरोग्यं भोग्य ऐश्वर्यं सर्वान् कामान् वाप्नुयात्।